श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकर्षिः श्रीसीतारामचन्द्रो देवता अनुष्टुप् सीताशक्तिः श्रीमद् श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः थ ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतम् वासोऽवसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढ सीता मुखकमल नानालङ्कारदीप्तम् दधतमुरुजटाम् मण्डनम् रामचन्द्रम् इति ध्यानम् चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् एक पूसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामो रामौ राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटा मुकुटमण्डितम् सासितून तू न स्वलीलया जगत्रातुम् आविर्भूतमजम् विभुम् राम रक्षाम् पठे प्राज्ञः पापघ्नीम् सर्वकामदा शिरोमे राघवः पातु फालन्द